శ్రీతారా ప్రత్యంగిరా కవచం. तारायाः स्तम्भिनी देवी मोहिनी क्षोभिनी तथा जृम्भिनी ब्राह्मिणी रौद्री संहारिण्यपि तारिणी। शक्तयोरष्टौ क्रमादेता शत्रुपक्षे नियोजिताः धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनीं श्रीं श्रीं मम शत्रून् स्तम्भय स्तम्भय। ॐ मोहिनीं श्रीं श्रीं मम शत्रून् मोहय मोहय। ॐ क्षोभिनीं श्रीं श्रीं मम शत्रून् क्षोभय क्षोभय। ॐ जृम्भिनीं श्रीं श्रीं मम शत्रून् जृम्भय जृम्भय। ॐ ब्राह्मिणीं श्रीं श्रीं मम शत्रून् ब्राह्मय ब्राह्मय। ॐ रौद्री श्रीं श्रीं मम शत्रून् सन्तापय सन्तापय। ॐ संहारिणी श्रीं श्रीं मम शत्रून् संहारय संहारय। ॐ तारिणीं श्रीं श्रीं सर्वपत्न्यः सर्वभूतेभ्यः सर्वत्र मां रक्ष रक्ष स्वाहा। फलश्रुतिः य इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्य त्वा हन्त्याच्छत्रून् न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा हेषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेन्नीलसरस्वतीम्। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इदं कवचं धियानो नित्यं धारयेन्नरः न क्वापि भयम् आप्नोति सर्वत्र जयम् आप्नुयात्। इति श्रीरुद्रयामाले श्रीमद् दुग्रतरा प्रत्यङ्गिरा कवचम्।